हरे कृष्णा। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम अज्ञातिमिरान्धस्य ज्ञानाञ्जलक्षलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन् इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यादेशतारिणे श्री कृष्णा चैतन्या प्रभो नित्यानंदा श्री अद्वैता गदाधरा श्रीवासादि गौर भक्तवृंदा। हरे कृष्णा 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 हरे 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 रामा रामा हरे हरे। हरे कृष्णा हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण चैप्टर हरे फोर। कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण हरे हरे कृष्ण माता जी। हरे कृष्ण माता जी। चैप्टर मैं क्या फोर ग्रुप कर से को फिफ्थ वन कर सो। हाँ माता जी। ओके चैप्टर फोर श्लोकस फ्रॉम 36 टू 41। 42 लेट अस स्टार्ट। हरे कृष्णा अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्रवेणैव सर्वं ज्ञानप्रवेणैव रुजिनम् रुजिनं संतरिष्यति रुजिनं संतरिष्यसि रुजिनं संतरिष्यसि अपि चेदपि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुजिनं संतरिष्यसि रुजिनं संतरिष्यसि अपि चेदसि पापेभ्यः अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुजिनं संतरिष्यसि श्लोक 37
यतै दांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा भस्मसात् कुरुते तथा यतै धांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा यतै धांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति हरे कृष्ण श्रद्धा 39 श्लोक श्रद्धावान् लभते ज्ञानम् श्रद्धावान् लभते ज्ञानम् तत्परः संयतेन्द्रियः तत्परः संयतेन्द्रियः
ज्ञानं लब्ध्वा परां शान्तिम् चिरेणाधि गच्छति श्रद्धावान् लभते ज्ञानम् तत्परः सम्यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधि गच्छति श्रद्धावान् लभते ज्ञानम् तत्परः सम्यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् चिरेणाधि गच्छति श्लोक 40 अग्नश्चा श्रद्धधानश्च संशयात्मा विनश्यति अयं लोकोऽस्ति नापरः सुखं संशयात्मनः अग्नश्च श्रद्धदानश्च संशयात्मा विनश्यति आयं लोकोऽस्ति नापरः सुखं संशयात्मनः श्लोक 41 योगसन्नन्यस्तकर्माणम् ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि हदन्ति धनञ्जया योगसन्न्यस्तकर्माणम् ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि भद्मन्ति धनञ्जया योगसन्न्यस्तकर्माणम् ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि पद्मन्ति धनञ्जया वन् मोर् लास्ट् श्लोक इस् देर् विल् फिनिश् इट् आफ् श्लोक 42 तस्माद् ज्ञानसम्भूतम् तस्माद् ज्ञानसम्भूतम्
रुत्स्तम् ज्ञानासि नात्मनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत तस्मादज्ञान सम्भूतम् रुत्स्तम् ज्ञानासि नात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत तस्माद्ज्ञानसम्भूतम् रुत्स्तम् ज्ञानासि नात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सत्तिति श्रीमद् भगवत गीतासु उपनिषत्सु ब्रह्म विद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः चतुर्थोऽध्यायः।